द्विनवतितमं दशकं 92 कर्ममिश्रभक्तिः। वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूत्वेतैर्निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पयेचित् प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयः तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैः अपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदयि विभो त्वत्प्रसादं भजेयम्। स्त्रीशूद्रास्त्वत्कथादि श्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तः बहुकथितमपि त्वामनाकर्णयन्तः दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता माम्। पापोऽयं कृष्णरामेत्यभिलपति निजं कूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि। भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमिद्धं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि न्वहितमतीन् तादृशं मा कृता माम्। श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्सृवाद्यङ्कितं अरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं संकीर्तनाद्यैः इह कलिसमये मानुषास्त्वां भजन्ते। सोऽयं कालेयकालो जयति मुररिपो यत्र संकीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलदनचिरात् त्वत्प्रसादं भजन्ते। जातास्त्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविषरसैः मा विभो वञ्चयास्मान्। भक्तास्तावत् कलौ स्युः द्रमिलभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीम् अनुकिल कृतमालाञ्च पुण्यां प्रतीचीम्। हा मामप्येतदन्तर्भवम् अपि च विभो किञ्चिदञ्चद्रसं त्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवाम्। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्ट खड्गोऽपि न विनिहतवान् सारवेदी गुणांशात्। त्वत्सेवाद्याशु सिद्ध्येत् असदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनम्। गंगा गीता च गायत्री अपि च तुलसिका कोपिका चन्दनं तत्
सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्ययत्नानि अयि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीति अभिदधुर्षयः तेषु मां सज्जयेताः देवर्षीणां पितॄणाम् अपि न पुनर्ऋणी किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माणि अखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्री गुरुवायूरप्पा शरणं श्री हरये नमः।